सर्पशुद्धिग्रहासनाय नमः सर्पशुद्धिग्रहमूर्धजे नमः नाहत्वजाय स्महेत्कस्ताय धीमहि तन्नो नाः प्रचोदयात् चादवेदशेषु नवामसोमराजीयतो निदहाति वेदः नः परिषदति दुर्गानि विश्वानावेव सन्दुन्धुरिता यज्ञेः तामग्निवर्णादपशातुलन्तिं वैरोचनीं कर्मफले जुदुष्टा दुर्गां देवीकं शरणमहं प्रपद्ये सुदरसिदरसे नमः अग्निं तुम्भारजानव्यस्वास्ति दुर्गानि विश्वाः ओष्ठपृथ्वी बहुलानवर्वेवादोकायितयाहिल्योः स्वाहा गोभिर्जुष्टमयिजो निहितं तवेन्द्रविष्णोर्निरञ्जरेम वैष्णवीं लोहितमाहयन्तामहे तन्नोर्के प्रचोदयात् स्वाहा तन्नोर्के प्रचोदयात् स्वाहा सर्वशुद्धिगृहासनाय नमः सर्वशुद्धिगृहमूर्धजे नमः स्वाहा सर्वशुद्धिगृहमूर्धजे तन्ननमाद सर्पशुद्धिगृहासनाय नमः सर्पशुद्धिगृहमूर्धजे नमः स्वाहा हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजा चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तामावह जातवेदो लक्ष्मीमनभगामिनीं यस्यां हिरण्यं विन्देयं कामस्त्वं पुरुषानकम् अश्विनो दृक्तः जातवेदस्तुं धुन्ननावादुरिदादिपुरुषे अग्नेतुं भारजानव्योऽस्मानुस्तिभिर्दुर्गाणि विश्वाः ओष्ठपृथ्वी बकुलानवर्वेवपादोकायतनजाह्योः हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजा चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तामावह जातवेदो लक्ष्मीमनभगामिनी यस्यां हिरण्यं विन्धेयं कामस्त्वं पुरुषानकम् अश्वपूर्वार्धमध्यामस्मिनाथप्रबोधिनी श्रियं देवी महत्वजे श्रीमार्देवी निषदां तां सोऽस्मिता हिरण्यप्राकार मात्रां प्रणन्तीं दृप्तां दर्पयन्ते पद्मेष्टितां पत्तवर्णां तामिहोपक्वजे सृजं चन्द्रां प्रभासायुराजुलन्तीं सृजल्लोके देवजुष्टामुदारां तामत्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मेणस्य तां त्वामृणे आदित्यवर्णे तपसोदितादो वनस्पतिक्षवृक्षोद बिल्वः तस्य फलानि तपसानुदन्तु मायान्तु राजाश्च वाक्या लक्ष्मीः उपैतु मां देवसहकीर्तिस्तमनिनाथः प्रादुर्बोधोऽस्मिरां जयस्मिन् कीर्तिमर्तिं च तातु मे क्षुत्तिभासावला ज्येष्ठामलक्ष्मीरासजां जहम् अबोधमतवृद्धिं च सर्वानुर्नदविग्रहात् गन्धद्वारां दुरादरिहा नित्यपुष्टां करीषिणीं ईश्वरीकं सर्वभूतानां तामिहोपक्वजे श्रेयं मनशक्काममापोधिं वाचक्षुभसीमहे अधूनां ब्रुवण्यस्य वै श्रीग्रयदामृतः कर्दमेन प्रजाभूजा वैषं भवगर्धमा इयं बाधय मे कुले मादरं भस्ममालिने आवस्सन्ददत्तानि शक्तिरवशमे गृहे नृजते मादराग्यस्त्रियं वादय मे कुले आत्रां स्तरिणीं पुष्टिं सुवर्णा हेममालिने सूर्याभिरण्मयं लक्ष्मीं जातवेदो महावः तामावह जातवेदो लक्ष्मीमनभगामिनी यस्याभिरण्यं प्रबोधङ्गाबोधास्य स्वानन्देयं पुरुषानहम् ॐ नमो नारायणाय विद्महे पुरुषाय विद्महे महादेवाय धीमहि